अभिवादनं दर्शकाः वार्तावल्याः अभिनवेऽस्मिन् अङ्के भवतां समेषां स्वागतम्। अहम् अस्मि रेखा सिंह, मया सह च विद्यते ऋषिराज पाठकः। अभिवादनमस्तु ऋषिराज। अद्य तावत् कान् कान् वृत्तविशेषान् बिभर्ति वार्तावली? अद्यतनाङ्के यूरोप् भाषा प्रभाव विभवे संस्कृतव्याकरणे शोधविधिना कृतभूरिश्रमया कार्मला मास्तरांश्चलो महाभागया समं शोधबोधोद्भवः संवादः गानादिकलाललामभूतस्य अतरुणस्यापि किशोरस्य व्यक्तित्वव्यक्तिः स्पर्धागीतश्रुतिश्चेति वैशिष्ट्यं भजन्ते। हन्त, शोधबोधगानकलाकुलितस्त्वं विस्मृतिं गतः कथं न स्मरसि नः प्रियम् अद्यतनशुभाषितवचनं? ननु स्मरामि द्रव्यशुद्धिसंस्कारहेतुप्रतिपादिकां सुभाषितरचनावचनावलीं। यथा पातुं शुद्धं जलम् आवश्यकं, तथैव भोक्तुमपि शुद्धं धनम्। अमुमेव भावं प्रस्तौति कुटिलस्यापि आचार्य चाणक्यस्य वृत्तिसरलत्वशिक्षकं सुवचनमिदम्। उपार्जितानां वित्तानां त्याग एव हि रक्षणं, तडागोदर संस्थानां परिवाह इवाम्भसाम्। नदियों का जल निरंतर बहते रहने से ही स्वच्छ रहता है, इसी तरह कमाए हुए धन की विगति निरंतर त्याग एवं सदुपयोग करते रहने से ही होती है। Just as the water of a river is constantly cleansed of impurities because of its flow, so does the value of wealth constantly increase when it is used for charity. रेखे सुभाषिते जलप्रवाहोपमां निशम्य वार्ता प्रवाहे वर्धितौत्सुक्योऽहम्। तर्हि क्रियतां तावत् वार्तानां प्रवाहे प्रवाही वार्तावगाहनम्। प्रधानमन्त्रिणा नरेन्द्रमोदिना हिमाचलप्रदेशे द्वात्रिंशदुत्तरसप्तशताधिकैकसहस्र मेगावाट् परिमितक्षमतायुता महत्त्वपूर्णा विद्युत्परियोजनात्रयी समुद्घाटिता। राष्ट्ररक्षार्थं बृहत्सङ्ख्यायां हुतिङ्गतानां जन्मभू हिमाचलप्रदेशः, तन्नागरिकाश्च तेन अभिवन्दिताः। सममेव प्रधानमन्त्रिणा पञ्जाबस्य लुधियानायाम् अनुसूचितजातिजनजाति उद्यमिता केन्द्रमपि उद्घाटितम्। भुवनेश्वरस्य एकस्मिन् नैज चिकित्सालयीये दुरापन्न भीषणाग्निकाण्डे आहत्य चतुर्विंशतिर्जनाः मृत्युमुपगताः, शताधिकाश्च व्रणिताः। ओडिशायाः मुख्यमन्त्रिणा नवीन पटनायकेन दुर्घटनाकारणान्वेषणादेशः प्रदत्तः। वाराणस्याः राजघाटसेतौ एकस्मिन् धार्मिक कार्यक्रमे भक्तजनानां ससम्भ्रम पलायनकारणात् चतुर्विंशतिर्जनाः कालग्रासीभूताः। घटनेयं वाराणसी चन्दौली क्षेत्रयोः मध्ये सञ्जाता। प्रधानमन्त्रिणा घटनामिमामुद्दिश्य शोकः प्रकटितः। सहैव तेन प्रधानमन्त्र्यापत्साहाय्यकोषात् मृतकानां प्रत्येकं परिजनेभ्यः लक्षद्वयात्मकस्य, वृणितेभ्यश्च 50,000-आत्मकस्य अनुग्रहराशेः प्रदानमपि समुद्घुष्टम्। कावेरी जलविवाद प्रकरणे उच्चतमन्यायालयेन स्वीयो निर्णयः संरक्षितः। अग्रिमनिर्णयं यावत् तमिलनाडुराज्याय प्रतिदिनं 2,000 क्यूसेक् मितं जलं कर्णाटकद्वारा प्रदास्यते। अवधेयास्पदमिदं यत् केरल तमिलनाडु कर्णाटकैः कावेरी विवाद प्रकरणे कावेरी प्राधिकरणस्य 70-2000-वर्षीयं निर्णयं विरुध्य उच्चतमन्यायालये वादश्रवणम् अभियाचितम् आसीत्। उत्तरप्रदेशे विधानसभा निर्वाचनेभ्यः प्राक् काङ्ग्रेस् दलम् आघातितम्। दलस्यास्य उत्तरप्रदेशीया वरिष्ठा नेत्री रीता बहुगुणा जोशी नवदिल्ल्यां भाजपादले सम्प्रविष्टा। अस्मिन्नवसरे भाजपाध्यक्षः अमितशाहोऽपि समुपस्थितः अवर्तत। काङ्ग्रेस् दलत्यागं प्रतिपादयन्ती रीता बहुगुणा जोशी अवदत् यत् सा लक्ष्यकेन्द्रितप्रहारविषये काङ्ग्रेस् दलीय व्यवहारेण अथ च खून् की दलाली सन्निभै वचोभिः आहता आसीत्। उपराष्ट्रपतिः मोहम्मद हामिद अंसारी अल्जीरियायाः नेतृभिः सह सम्भाषणं व्यदधात्, यत्र उभाभ्यां राष्ट्राभ्याम् आतंकवादं विरुध्य युग्मत् प्रतिबद्धता प्रकटिता। सममेव हाइड्रोकार्बन उर्वरकोत्पादन औषधान्तरिक्षक्षेत्रीय सहयोग सहमत्यार्थं चर्चा सञ्जाता। दिल्ल्युच्चन्यायालयेन मुख्यमन्त्रिणः अरविन्द केजरीवालस्य सा याचिका निरस्ता यस्यां तेन आत्मानं विरुध्य आपराधिकमानहानि प्रकरणे वादश्रवणस्य स्थगनम् अभियाचितम्। दिल्ल्याः मुख्यमन्त्रिणं केजरीवालं समेत्य अन्यान् आपदलीयान् पञ्चनेत्रीन् विरुध्य वित्तमन्त्रिणा अरुणजेटलिना याचिका इयं प्रस्तुता आसीत्। भारतीय स्टेट बैंकं समेत्य विविधबैंकैः वित्तीया नियमिततां वारयितुं 32,00,000+निजोपभोक्तॄणां डेबिट कार्ड इति धनाहरणपत्राणि निरस्तीकृतानि उत वा प्रत्यावर्तितानि। निर्णयोऽयं ATM प्रबन्धसमवाये प्रपत्रादिचौर्यानन्तरं गृहीतः। इराकसेनया ISIS गुल्मस्य प्रभावात् मोसुलं मोचयितुं युद्धम् आरब्धम्।
अस्मिन् संघर्षे इराकीय सेना शिया मिलिशिया समवायः कुर्द योद्धारः नाटो समवायश्च सम्मेलिताः सन्ति। मोसुले च विगतेषु त्रयोदश वर्षेषु बृहत्तमोऽयं सैन्यप्रतिसंघर्षः। चीनेन प्रथमवारं मानवयुक्तं अन्तरिक्षयानम् अन्तरिक्षे प्रेषितम्। यानेनानेन द्वौ यात्रिणौ त्रिंशत् दिवसेभ्यः अन्तरिक्षप्रयोगशालायां प्रेषितौ। चीनेन द्वात्रिंशदुत्तरद्विसहस्रवर्षं यावत् निजान्तरिक्षकेन्द्रस्थापनम् उद्घुष्टं वर्तते। भारतीय क्रिकेट नियंत्रण प्राधिकरण प्रकरणे उच्चतम न्यायालयेन समादिष्टं यत् बीसीसीआई शीघ्रातिशीघ्रं लोढा समितेः अनुशंसा विनिमयन प्रकरणम् उद्दिश्य न्यायालये प्रतिवेदनं प्रस्तुयात्। लोढा समितिश्चापि स्वतंत्र लेखा परीक्षकं नियोजयेत् यः बीसीसीआई प्राधिकरणस्य विविध निविदानाम् अन्वेषणं विधास्यति। संस्कृतस्य ज्ञानेन विज्ञानेन वा न केवलं भारतमेव विद्योतितं राजते प्रत्युत सकलमपि जगदनया पावितम्। न केवलं ज्ञानेन विज्ञानेन वा अपि तु अनया भाषया निखिलं भाषाभुवनमपि स्वभव्यप्रभावविभवैः प्रभावितम्। भाषा तु व्याकरणेन प्रयोगेण वा जीवति। व्याकरणप्रसङ्गे च वैयाकरणकुलशेखरीभूतः वीणापाणिपाणिः पाणिनिरेव मुनिः स्मर्यते यस्य व्याकरणं विश्वव्याकरणानि पुष्णाति। आम् सत्यं भणसि। न केवलम् एशिया एव प्रत्युत यूरोपमपि अनया स्वरसवर्षगिरा विमुग्धीकृतमस्ति। समीचीनम्। यूरोपीयभाषाः अपि संस्कृतव्याकरणम् उपजीवन्ति। आम् एतदेव तथ्यं प्रतिपादयति शोधबोधोद्धुरा विदुषी कार्मला मास्तरांश्चलो महाभागा अस्मिन् त्रिज्या प्रभागे स्वज्ञानगभीरया शोधगिरा संवादमुखेन। नमस्कारः। अद्य वार्तावल्याः विशिष्टसंवादार्थं मया सह विद्यते इटली देशस्य संस्कृतस्य प्रथिता विदुषी कामला मास्तरांजलो महाभागा। नमस्कार। नमस्कार। वेलकम टू द शो। नाइस टू मीट यू। थैंक यू। फर्स्ट ऑफ ऑल कामला, वी वुड लाइक टू नो अबाउट योर एसोसिएशन विद द लैंग्वेज संस्कृत। हाउ डिड द लव अफेयर एक्चुअली बिगिन? Well, actually, I was in love with old languages. In Italy, we had to study old Greek and Latin. So I attended the university in order to study those languages. Okay. Through the study of Indo-European linguistics, I discovered Sanskrit, and I immediately fell in love with this beautiful language. Also because it has a beautiful literature, enchanting literatures, both on the philosophical and on the literary side. Which Indian classical texts, Sanskrit classical texts, have influenced you the most? Well, actually, it was by chance, but I fell in love with Vyakarana. Okay. So Shastra, Shastric text, among those texts, I was much more into the linguistic speculation. So basically Vyakarana. And I was interested in the tradition, not only in India, but also in how Europe received this whole ancient, old, and enchanting, very interesting grammatical tradition which was born in India. Right, that is what your research is on. So you've researched extensively on the arrival of Sanskrit grammar in the West and also the influence that it has had on the grammar of other European languages and the etymology of other European languages. If you could share some of that with our viewers. There are a lot of etymology which are actually based on the comparison with Sanskrit roots. Mm-hmm. Many European words are strictly connected to Sanskrit roots. Mm-hmm. And that's very interesting. I researched on that field, on that side. Beyond the etymology, the strict etymology, there are all these grammar texts, this etymology, etymologies made by Indians itself, by himself, by Panini, and so on, which were received by Europeans between the 18th and the 19th century. Mm-hmm. So I was mainly interested in the historical point of view and historical perspective.
how Europeans arrived to understand, eventually succeeded in understanding this strict connection with Sanskrit and all this in Indo-European linguistics matter. Actually, I'm working on the root brew right now, which is actually strictly connected. Brew, bravimi, it means to stay, to say, to speak, to tell. It is strictly connected both to Slavic languages, Iranic language. There's an Iranic root, mrao, which actually means to say, to speak, to tell, and is already in Avestan. And also Tokharian language from the Chinese Turkestan area. So many languages have this actually the same root. Other example, for example, we have Brahman, the word Brahman, which is actually very difficult to understand the etymology. For example, it has been connected both to the very famous Greek word morphē, which means shape, form, and we can find this root, for example, in an English word like morphology. Right. It has been connected to Sanskrit Brahman, actually, this morph, this, yes. And also on the, it has been connected to a Latin word, which is flamen, which actually means priest. Oh. So the etymology are not always well settled. You have visited India several times. Yes. So how have these visits influenced your understanding of the language? Language is not just, you know, a structure. Right. It is the vahana, how can I say, the vehicle, yeah, the vehicle. Of a culture, of a perspective, a darshana, a point of view. So to go deeper into this point of view, in this culture, in the literature, you have basically to know the background, the people. We know a little secret about you, that you're not only a Sanskrit scholar, but also a boxing enthusiast. So how do these two things go together? Well, yeah, it's true. Actually, I went into boxing quite late in my life, after having studied Sanskrit for many years. It was just by chance I first entered a boxing gym. And I actually fell in love with this sport, also because by chance I discovered that it was strongly connected also to India and to women to women in particular, because one of the most important female boxer actually is from India, who is Mary Kom, actually. So she inspired me, and I tried to do my best. Thank you very much for being here with us for on Vartavali. We are really delighted to have you on our show. Thank it was you. A pleasure for me. Thank you. Thanks. Rishi Raja, Bharatiya Vyakarana Jnana Gaurava Guna Pragunitam Mumudyate Me Manaha. भाषाज्ञानमेव व्याकरणस्य लक्ष्यं भवति तदपि सरलविधिना व्याकरणज्ञानम् अतिमात्रमुपकारि एतदर्थमेव वार्तावल्यां सरलसंस्कृतशिक्षणसङ्कल्पना पदमादधाति तर्हि अविलम्बं चलामः सरलतरलं संस्कृतशिक्षणं प्रति नमस्कारः भवतां भवतीनां च अद्य पुनः वार्तावल्यः संस्कृतशिक्षणक्रमे स्वागतं प्रथमं तावत् पुनरभ्यासः व्यजनात् वायुः प्रवहति वार्तायाः ज्ञानं प्रसरति व्यजनात् वायुः प्रसरति व्यजनेभ्यः वायुः प्रसरति वार्तायाः ज्ञानं प्रसरति वार्ताभ्यः ज्ञानं प्रसरति वृक्षात् फलं पतति वृक्षात् फलं पतति वृक्षेभ्यः फलानि पतन्ति वृक्षेभ्यः फलानि पतन्ति पत्रिका पत्रिकाभ्यः पत्रिकाः पत्रिकाभ्यः पत्रिकायाः ज्ञानं प्रसरति पत्रिकायाः ज्ञानं प्रसरति पत्रिकाभ्यः ज्ञानं प्रसरति छात्रा शिक्षिकायाः पठति छात्राः शिक्षिकाभ्यः पठति पुस्तकात् संस्कृतं प्रसरति पुस्तकेभ्यः संस्कृतं प्रसरति पुस्तकेभ्यः बहु सम्यक् भवती अत्र आगच्छतु
भवती यत्र आगच्छतु, भवती अपि यत्र आगच्छतु। एषा प्रीतिः, एषा दीक्षा, एषा गजाला, एषा भूमिका, एता बालिकाः। भूमिका बालिकाभ्यः दक्षिणा, भूमिका काभ्यः दक्षिणा, भूमिका बालिकाभ्यः दक्षिणा। एषा प्रीतिः, प्रीतिः बालिकाभ्यः उत्तरा, प्रीतिः काभ्यः उत्तरा, प्रीतिः बालिकाभ्यः उत्तरा। बहु सम्यक्, समीचीनं। गच्छन्तु, भवान् अत्र आगच्छतु, भवान् अत्र आगच्छतु, भवानपि अत्र आगच्छतु। एषः सतेन्द्रः, सतेन्द्रः छात्रेभ्यः कनिष्ठः। सतेन्द्रः केभ्यः कनिष्ठः? छात्रेभ्यः कनिष्ठः। एषः हरिश्चन्द्रः, हरिश्चन्द्रः छात्रेभ्यः ज्येष्ठः। हरिश्चन्द्रः केभ्यः ज्येष्ठः? हरिश्चन्द्रः छात्रेभ्यः ज्येष्ठः। बहु सम्यक्, समीचीनं। गच्छन्तु। एवमेव कन्दुकं, कन्दुकानि, कन्दुकं, कन्दुकानि। कन्दुकात् फलं श्रेष्ठं, कन्दुकात् फलं श्रेष्ठं। बहु सम्यक्। कन्दुकेभ्यः फलं श्रेष्ठं, केभ्यः फलं श्रेष्ठं? बहु सम्यक्, समीचीनम्। एवमेव बहुवचने वदन्तु कृपया। चातकः, कोकिलः, माता मातृभ्यः, गुरुः, गुरुभ्यः, शिशुः, जननी, नारी, वर्तिका, पिता पितृभ्यः, हरिद्रा, हरिद्राभ्यः। बहु सम्यक्। लेखनी, लेखन्या, लेखनीभ्यः मसी निस्सरति, लेखनीभ्यः मसी निस्सरति। सम्प्रति एकं गीतं, वृक्षेभ्यः फलानि पतन्ति, वल्लीभ्यः पत्राणि पतन्ति, रोगेभ्यः जीवा त्रस्यन्ति, शत्रुभ्यः सेनाः रक्षन्ति, ग्रामेभ्यः जनाः गच्छन्ति, शालाभ्यः छात्राः गच्छन्ति, गुरुभ्यः शिष्याः पठन्ति, वार्ताभ्यः वार्ता प्रसरन्ति। बहु सम्यक्। साम्प्रतं सम्पन्ना इयं कक्षा। आगामिसप्ताहे पुनः समागमिष्यामः। तावत्पर्यन्तं नमस्कारः। ऋषिराज, कस्मै कलाललामभूताय व्यक्तित्वाय कल्पते श्रद्धाञ्जलिः? शृणु तावत्। चलच्चित्रजगत्पार्विकशर्वरीश्वरस्य चान्द्रीं प्रभामिव स्वमधुरस्वरलहरीं श्रावयते विद्योतमानाय अतरुणायापि किशोरकुमाराय अभ्यर्पतेयं श्रद्धाञ्जलिः। क्या ख्याल है आपका, रूप का तुम हो खजाना, तुम हो मेरी जान ये माना, लेकिन पहले दे दो मेरा पाँच रुपया बारह आना, पाँच रुपया बारह आना। कला वैविध्य विभूषितस्य किशोर कुमारस्य तु एकैकोऽपि कलाविलासः कलोपासकानां कृते सम्मोहनरूपः एव सिद्धः। मेरे सपनों की रानी कब आएगी तू, आए ऋतु मस्तानी कब आएगी तू, बीती जाए जिंदगानी कब आएगी तू, चलिया तू चलिया। चलचित्रोद्योग सम्बद्धासु निर्मितिः, निर्देशनम्, अभिनयः, सङ्गीतनियोजनं, गायनं चेति नानाविधासु विधासु सिद्धहस्तोऽयं कलाकारः सर्वतः सर्वथा च अनुपमयः प्रकीर्त्यते। मेरी प्यारी बिन्दु, मेरी भोलीरी बिन्दु, मेरी माथेरी बिन्दु, मेरी सिन्दूरी बिन्दु, मेरी बिन्दूरी बिन्दु,
मेरी प्रेम की नैया बीच भंवर में गुड़गुड़ गोते खाए झटपट पार लगा दे झटपट पार लगा दे। किशोरेण तावत वृंद गायकत्वेन चलचित्रोद्योगे पदार्पणं विहितम्। तो फिर किशोर कुमार तैयार है। षट्चत्वारिंशदधिकैकोनविंशतिशततमे वर्षे शिकारी नामका चलचित्राद् अभिनय जीवनम् आरब्धम्। अरे वाह रे लैला, पृथ्वीराज चौहान के डायलॉग मजनू पे चिपका रहा है लाहौरी। अरे अरे तेरी तो बुद्धि भ्रष्ट हो गई, बुद्धि, एक डायलॉग ठीक से नहीं बोल पाता। ततश्चारभ्य नैकेषु उत्कृष्ट प्रभावाधायी चलचित्रेषु किशोरेण स्वीयः समर्थाभिनयो मुद्रांकितः। किशोरकुमारस्य अभिनयपाटवमिव तदीयं गानकौशलमपि तस्मै समधिक लोकप्रियतापादकं सिद्धम्। जरूरत है, जरूरत है, जरूरत है एक श्रीमती की, कलावती की सेवा करे जो पति की। जरूरत है, जरूरत है, जरूरत है। सचिन देव बर्मनेन च हीरकस्य परिष्करणमिव किशोरस्य कलेयं संस्कारिता संपोषिता। किशोर पंचमयोर्युगमस्तु संगीत विश्वे महदुत्क्रांतिकरः प्रकीर्त्यते। झूठा ही सही पल भर के लिए कोई हमें प्यार कर ले, झूठा ही सही। विंश शताब्दीये सप्तमाष्टम दशाब्दद्वये राजेश खन्ना अमिताभ बच्चन समेतानां समेषामपि ख्यातनाम नायकानां कृते पर्याय स्वरत्वेन प्रतिष्ठांगतः आसीत् किशोरः। पान चबा अरे ऐसा झटका लगे जिया पे पुनर्जन्म हो जाए। बाल सुलभ चापल्ययुतः प्रफुल्लित चेताश्च सन् अन्वर्थनामा इव किशोरोयं कलानुरागिणां मनोराज्येषु चिराय अधिराजिष्यते, तेषां स्मृतिकुञ्जेषु च नवोन्मीलित कुसुममिव नवस्फूर्तिप्रदः सेत्स्यति। हर शाम आँखों पर तेरा चल लहराए, हर रात यादों की बारात ले आए। मैं सांस लेता हूँ तेरी खुशबू आती है, एक महका महका सा पैगाम लाती है। मेरे दिल की धड़कन भी तेरे गीत गाती है, विगतांके अस्यैव गीतकला ललामस्य एव गीतस्य परिणामोद्घोषणा अभूत्। नूतनं स्पर्धा गीतं स्मारयतु। तदेव सूचयामि, आदौ मदीय प्रश्नस्य उत्तरं ददातु। क्रुद्धः हृष्टो वाचनः कथं व्यवहरति? अयि विषयान्तरस्य को हेतुः? पूर्वं मत्पृष्टम् उत्तरतु। रेखे क्रुद्धः हृष्टश्च जनः किमपि कर्तुं शक्नोति, अपशब्दान् उच्चारयति, वाक्कलहं विदधाति, ततश्च केनचित् अन्येन अनुरोधितः सन् प्रसीदत्यपि। अमुमेव भावम् अभिव्यञ्जयति अस्मदीयं नवीन स्पर्धा गीतम्। सैया छेड़ देवे ननद चुटकी लेवे, ससुराल गेंदा फूल सास गारी देवे, देवर समझा लेवे ससुराल गेंदा फूल। छोड़ा बाबुल कांगना भावे डेरा पिया का, सास गारी देवे गीतस्यास्य गेयतानुकूल मौलिकानुवाद प्रेषणाय अन्तिमावधिरस्ति अस्यैव मासस्य चतुर्विंशो दिनांकः। निर्णयोद्घोषणञ्च एकोनत्रिंशत् दिनांके विधास्यते। सज्जी भवन्तु भवन्तः। दर्शकाः, इदानीं च वेलास्ति अस्माभिः सह भवतां संवादस्थापकानां पत्राणां विमर्शस्य। डी एन् दाब्गे लिखति यत्
मह्यं वार्तावल्याः विगते अंके डॉक्टर मसरूर अहमद बेग महोदयस्य साक्षात्कारः अरोचत अथ च छूकर मेरे मन को इति गीतस्य अनुवादोपि भृशम् अरोचत। भवदीय स्नेहराग रंजितानि इमानि भावपूर्ण पत्राणि अनुदिनं संख्यात्मक वृद्धिम् अधिगच्छन्तु इत्येव कामयन्तः सकलेभ्यश्च निरामय जीवनं कामयन्तु वयं सम्प्रति प्रयामः आगामि सप्ताहे पुनरागमनाय। नमस्कारः शुभं भवतु। जल प्रवाह पावितस्थले कलेवलम्ब्य लम्बितांबुजङ्गतुङ्गमालिकाढमट्टमट्टमन्निनादमट्टमर्वयं चकार चण्डताण्डवं तनोतु नः शिव शिव। संभ्रम प्रमन्न